अद्य अस्माकं सर्वेषां कृते आनन्दमहोत्सवः वर्तते। यत् अविच्छिन्न गुरुपरम्परा प्राप्त कूडली शृंगेरी मठे उत्तरायणे पीठाधीशपदं स्वीकृतवतां जगद्गुरूणां श्री विद्या विश्वेश्वर भारती स्वामी महाराजानां वंदना कार्यक्रमः वर्तते। तत्र वयं सर्वे सम्मिलिताः स्मः। इदानीम् अस्माकं भारतवर्षे अन्यत्र च या धर्मसंरक्षणपरम्परा वर्तते सा भगवद्वेदव्यास आद्यशंकराचार्य मूलिकैव वर्तते। यतः वेदानां संरक्षणं वेदार्थस्य निश्चितरूपेण प्रकाशनं ब्रह्मसूत्रादि रचनया वेदव्यासैः कृतं तथैव प्रस्थानत्रयी भाष्येण आद्यशंकराचार्यैः कृतं। तथैव कंचन भागं गृहीत्वा अनेके संप्रदायाः तत्तत्काले धर्मरक्षणार्थं भगवदादेशेन अस्मिन् जगति प्रादुर्भूताः। तर्हि यत् मुख्यं कार्यं वेदार्थः धर्मः तद्रक्षणं, वेदार्थः परमधर्मः ब्रह्म तज्ज्ञानं। बृहदारण्य स्वल्पेनैव